अग्निर्नः पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विलक्षणम् अविरासं जुहोदन यस्य भान्तिरश्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वा सकृत्तिकाभिरभिसंवसानः अग्निर्नो देवस्सु विदे दधातु प्रजापते रोहिणी वेतु पत्नी विश्वरूपा बृहती चित्रभानुः सा नो यज्ञस्य सुविते दधातु यथा जीवेम शरदः सवीराः रोहिणी देव्युदगात् पुरस्तात् विश्वारूपाणि प्रतिमोदमानः प्रजापतिगं हविषा वर्धयन्ति प्रिया देवानामुपयातु यज्ञम् सोमो राजा मृगशीर्षेण आगन् शिवन्नक्षत्रम् प्रियमस्य धाम आप्यायमानो बहुधा जनेषु रेतः प्रजाय यजमाने दधातु यत्ते नक्षत्रम् मृगशीर्षमस्ति प्रियगो राजन् प्रियतमम् प्रियाणाम् तस्मै ते सोमहविषा विधेम द्विपदेशम् चतुष्पदे आर्द्रया रुद्रः प्रथमानयेति श्रेष्ठो देवानाम् पतिरग्निजानाम् नक्षत्रमस्य हविषा विधेम मानः प्रजागौरीर्षण्मोदवीरान् एते रुद्रस्य परिणो वृणक्तु आर्द्रा नक्षत्रम् जुषदागुं हविर्नः प्रमुञ्चमानो दुरितानि विश्वा अपाघजगुं सन्नुदधामरादिम् पुनर्नो देव्यजति स्पृणोतु पुनर्वसो नः पुनरेता यज्ञम् पुनर्नो देवा अभियन्तु सर्वे पुनः पुनर्वो हविषा जगामः एवान देव्यदितिर्नर्वान् विश्वस्य भर्त्री जगतः प्रतिष्ठा पुनर्वसु हविषा वर्धयन्ति प्रियम् देवानामप्येतु वासः बृहस्पति प्रथमम् जायमानः ऋष्यन्नक्षत्रमभिसम्बभूव श्रेष्ठो देवानाम् पृतनासु विष्णुः दिशोऽनु सर्वा अभयन्नो अस्तु ऋष्यः पुरस्तादुतमध्यतो नः बृहस्पतिर्नः परिपातु पश्चात् द्वेषो अभयम् वृणुताम् सुवीर्यस्य पतयस्याम इदगो सर्पेभ्यो हविरस्तु दुष्टम् आश्रेषा येषामनुयन्ति चेतः ये अन्तरिक्षम् पृथिवीम् चिरन्ति तेन सर्पासो हवमागमिष्ठाः ये रोचने सूर्यस्यापि सर्पाः ये दिवम् देवीमनुसञ्चरन्ति येषामाश्रेषानुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि उपहूताः पितरो ये मघासो मनोजवदः सुकृतः सुकृत्याः तेनो नक्षत्रे हवमागमिष्ठाः स्वयाभिर्यज्ञम् प्रयतम् जुषन्ताम् ये अग्निदग्धा येनग्निदग्धाः ये मल्लोकम् पितरः क्षिरन्ति यागश्च विद्मयागो च न प्रविद्म मघासु यज्ञगो सुकृतम् जुषन्ताम् गवाम्बलिर्फल्गुनी नाम सित्वम् तदर्यमन्वरुणमित्रचारो तन्वावयगो सनितारगो सनीनाम् जीवा जीवन्तमुपसंविषेम ये नेमा विश्वा भुवनानि सञ्जिता यस्य देवा अनुसंयन्ति चेतः हर्यमा राजा जनस्तु विष्मान् फल्गुनीनामृतगौरवेदे श्रेष्ठो देवानाम् भगवो भगासि तत्त्वाविदः फल्गुने स्वस्य विद्यात् अस्मभ्यम् चत्रमजरगो सुवीर्यम् गोमदश्ववधुपसन्नु देह भगो हदाता भगैर्प्रदाता भगवो देवे फल्गुनीराविवेश भगस्येत्रम् प्रसमम् गमेम यत्र देवैः सदमादम् मदेम आयातु देवः सवितोपयातु हिरण्यरेण सुभृता रथेन वहनहस्तमो सुभगम् विद्मनापसम् प्रयच्छन्तम् वपुरिम् पुण्यमच्छा हस्तः प्रयच्छत्मृतम् वसीयः दक्षिणेन प्रतिगृह्णीमयेन दातारमद्य सविता विधेय यो नो हस्ताय प्रसुवाति यज्ञम् त्वष्टा नक्षत्रमभ्येति चित्रा सुभगुंसंयुवतिगो रोचमानाम् निवेदन्नमृतान्मत्यागश्च रूपाणि विगुंसन् भुवनानि विश्वा तन्न स्पष्टा तदु चित्रा विदष्टाम् तन्नक्षत्रम् भूरिडास्तु मह्यम् तन्नः प्रजाम् वीरवती गोसनोतु गोविर्नो अश्वैः समनक्तु यज्ञम् वायुर्नक्षत्रमभ्येति निष्ट्या ऋग्मशृङ्गो वृषभोरोरुबाणः समीरयन् भुवनामादरिष्वा
अपद्वेषागंसिनुरामराजेः तदनिष्ट्या शृणोतु तन्नक्षत्रम् भूरिदास्तु मह्यम् तन्नो देवासो अनुजानन्तु कामम् यथा तरे मधुरितानि विश्वा दूरमस्मच्छत्रवो यन्तु भेदाः तदिन्द्राग्ने कृणुतान् तद्विषागे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात् पुरस्तादभजन्नोऽस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठाविन्द्राग्ने भुवनस्य गोपौ नक्षत्रोऽबाधमानौ अभक्षुधन्नु ददामरादिम् पूर्णा पश्चादुदपूर्णा पुरस्तात् उन्मध्यतः पौर्णमासेजाय तस्याम् देवाधिसंवसन्तः उत्तमेनाक इह मादयन्ताम् पृथ्वी सुवर्चाय पतिः सदोषाः पौर्णमास्युतकाक्षोभमाना आप्यायजन्ते दुरितानि विश्वा पुरन्दुहाय यजमानाय धन्यम् रज्ञास्म हव्यैर्नमसोपसद्या मित्रम् देवम् मित्रदेयन्नोऽस्तु अभिषा वर्धयन्तः शतम् जीवेम शरदः सवीराः चित्रम् नक्षत्रमुदगात् पुरस्तात् अनुराधा स इति यद्वदन्ति तन्मित्र एति पथिभिर्देवयानैः हिरण्यदैर्वितदैरन्तरिक्षे इन्द्रो ज्येष्ठामनुनक्षत्रमेति यस्मिन् वृत्रम् वृत्रतोर्ये ददार तस्मिन् भरममृतम् दुहानाः युगन्तरे मधुरिदिन्दुरिष्टिम् पुरन्दराय वृषभाय कृष्णवे अशानाय सहमानाय मीढुषे इन्द्राय ज्येष्ठा मधुमद्दुहाना पुरम् कृणो देवमानाय लोकम् मूलम् प्रजाम् वीरपतीम् विदेगाम् पराचेतनिर्गतिः पराचा गोभिर्नक्षत्रम् वधुभिः समक्तम् अहद्भूयाज्यजमानाय मह्यम् अहन्नो अद्यसु पिते ददातु मूलन्नक्षत्रमिति यद्वदन्ति पराचीम् वाचा निगडतिम् ददामि शिवम् प्रजायै शिवमस्तु मह्यम् या दिव्या आपयसा सम्बभूवुः या अन्तरिक्ष उदपास्तिवीर्याः या सावषाढा अनुयन्ति कामम् तान आवश्यकस्यो न भवन्तु याश्च कोऽप्यायाश्च नाद्याः समुद्र्याः याश्च वैशन्ते रथप्रासचीर्याः यासावषाढा मधुभक्षयन्ति तान आवश्यकस्यो न भवन्तु तन्नो विश्वे उपशृण्वन्तु देवाः तदषाढाभिसंयन्तु यज्ञम् तन्नक्षत्रम् प्रजलाम् पशुभ्यः वृष्टिर्यजमानाय कल्पताम् शुभ्रा कन्याय मदयः सुमेरः कर्मकृतः सुकृतो वीर्यावतेः विश्वान् देवान् हविषा वर्धयन्तेः अषाढाः काममुपयान्तु यज्ञम् यस्मिन् ब्रह्माभ्यजत् सर्वमेतत् अमुञ्च लोकमिदमूत सर्वम् तन्नो नक्षत्रमभिजिद्विजित्य त्रयम् ददात्वहर्णीयमानम् उभो लोकौ ब्रह्मणा सञ्जितेमौ तन्नो नक्षत्रमभिजिद्विजष्टा तस्मिन् वयम् पृतनाः सञ्जरेम तन्नो देवासो अनुजानन्तु कामम् शृण्वन्ति श्रोणामृतस्य गोपा पुण्यामस्या उपशृणोमि वाचम् महीम् देवीम् विष्णुपत्नीमजोर्याम् प्रतीचीमेनागुम् हविषा जगामः त्रेधा विष्णुरुगायो विचक्रमे महीम् दिवम् पृथिवीमन्तरिक्षम् तच्छ्रोणैरिश्रव इच्छमाना पुण्यश्लोकम् यजमानाय गृह्णवति अष्टौ देवावसवः सोम्यासः चतुस्रो देवीरजराश्रविष्ठाः ते यज्ञम् पान्तु रजसः परस्तात् संवत्सरेण ममृतग्रः स्वस्ति यज्ञन्नः पान्तु वसवः पुरस्तात् दक्षिणतो वियन्तु श्रविष्ठाः पुण्यम् नक्षत्रमभिसंविशाम मानो अराजिरघशंसागन् क्षत्रस्य राजा वरुणोऽधिराजः नक्षत्राणागुंशदपि षड्वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः शतगुंसहस्राभेषजानि दत्तः यज्ञन्नो राजा वरुण उपयातो तन्नो विश्वे अभिसंयन्तु देवाः तन्नो नक्षत्रगुंशदपि षड्युषाणम् प्रतिरद्भेषजानि अजैकपादुदगात् पुरस्तात् विश्वाभूतानि प्रतिमोदमानः तस्य देवाः प्रसमयन्ति सर्वे
रोष्टपदासो अमृतस्य गोपाः विभ्राजमानस्य विधान उग्रः आन्तरिक्षमरुहनगन्या रघुं सूर्यं देवमजमेकपादम् रोष्टपदासो अनुयन्ति सर्वे अहिर्बुध्नियः प्रथमानयेति श्रेष्ठो देवानामुतमानुब्राह्मणा सोमपाः प्रोष्ठपदासो अभिरक्षन्ति सर्वे चत्वार एकमभिकर्म देवाः इति यान् वदन्ति ते बुद्ध्निजम् परिषद्यग्स्तुवन्तः अहिगो रक्षन्ति नमसोपसद्या ऊषा रेवत्यन्वेति पन्था पुष्टिपते पशुपावाजवस्त्यौ इमानि हव्या प्रेराजुषाण सुवैर्नौयानैरुपयाना यज्ञम् क्षुद्रान् पशून् रक्षतु रेवतीनः गावो नो अश्वाकुम् अन्वेतु भूषा बहुधा विलोपम् वाचको सनुताय यजमानाय यज्ञम् तदश्विनावश्वयुजोपजाता शुभङ्गमिष्टो सुजमेभिरश्वैः स्वन्नक्षत्रगो हविषा यजन्तो मध्वा सम्पृक्तौ यजुषा समक्तौ यौ देवानाम् हृदयो हव्यबाहो विश्वस्य दूतामृतस्य गोपौ तौ नक्षत्रम् जुजुषाणोपजाता नमोऽश्विभ्याम् कृणमोऽश्वजुभ्याम् अपपाप्मानम् भरणीर्भरन्तु राजा भगवान् विजष्टा लोकस्य राजा महतो महानि सुगण्डः पन्थामभयम् कृणोतु यस्मिन्नक्षत्रे जमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रम् हविषा जदाम अपपाप्मानम् भरणीर्भरन्तु निवेशने सङ्गमने वसूनाम् विश्वारूपाणि वसून्यावेदरन्ते सहस्रपोषकम् सुभगारराणासाना गणपत्यसा संविधाना यत्ते देवादुर्भागते जममावास्ये संवसन्तो महित्वा सानो यज्ञम् विवृह विश्ववारे रयिन्नो दे सुभगे सुवीरम्।